अध्यक्षवर्यान् उपस्थितांश्च विदुषः अभिवन्द्य शक्तिवादे युष्मदस्मत्पदयोः शक्तिविचारः इत्यमुम् अंशम् अधिकृत्य यथाकालं किञ्चित् निरूपयितुम् उत्सवे तत्र ఈ విషయంలో కూడా సభవారికి పరిచయం కోసం బ్రహ్మశ్రీ అంబడిపూడి రాజేశ్యామ అవధాని గారు ఆయన ముందు కృష్ణ యజుర్వేదం క్రమాంతం అధ్యయనం చేశారు. తర్వాత తర్కశాస్త్రం అంతా పూర్తిగా చదివి తర్కశాస్త్రాన్ని పాఠం చెప్పి తర్కశాస్త్రానికి పరీక్షాధికారిగా కూడా వ్యవహరించారు. కాంచీపురంలో కొంతకాలం పనిచేసి ఇప్పుడు తిరుపతి రాష్ట్రీయ సంస్కృత విద్యాపీఠంలో వెంకటేశ్వర వేద విశ్వవిద్యాలయంలో అధ్యాపకులుగా పరిశోధక విభాగానికి నిర్దేశకులుగా డైరెక్టర్గా కూడా పనిచేస్తున్నారు. ఆయన ఇప్పుడు తర్కశాస్త్రంలో గదాధర భట్టాచార్యులు రాసిన శక్తివాద గ్రంథంలో యుష్మశబ్దం అస్మశబ్దం ఈ శబ్దానికి అర్థం ఏంటి అనేది విచారణ చేస్తారు. దాన్ని అనువాదం చేయమని మాత్రం దయచేసి అడగద్దు. నైయాయిక గ్రంథాలకి అనువాదం చెప్పే అవకాశం కష్టం. పూర్తి ప్రణాళిక ప్రక్రియాపరంగా దాని టెక్నికల్ టర్మ్స్ తోటి ఉంటుంది విచారణ అంతా. యుష్మత్ శబ్దానికి అర్థం ఏంటి, అస్మత్ శబ్దానికి అర్థం ఏంటి, అవి కూడా స్వయం ఉచ్చరితముల పరోక్ష ఉచ్చారితముల ఇలాంటివన్నీ విచారణ ఉంటాయి. దానికి అర్థాలన్నీ విచారణ గదాధర భట్టాచార్య వారు రాశారు. అది ఇప్పుడు విచారణ వింటాము. सामान्यतः स्वसंबोध्य युष्मत्पदस्य शक्तिः स्वोच्चारयितरे च अस्मत्पदस्य शक्तिः इति स्वीक्रियते. स्वसंबोध्यो नाम अत्र स्वपदेन अस्मच्छब्दः स्वीक्रियते. स्वसंबोध्यो नाम स्वघटितवाक्यजन्यबोधाश्रयत्वेन वक्त्रभिप्रेतः यः तस्मिन्नेव तत्पदस्य शक्तिः युष्मत्पदस्य शक्तिः. एवं स्वोच्चारयितरि अस्मत्पदस्य शक्तिः इति उच्यते. अत्र स्वपदेन अस्मच्छब्दः स्वीक्रियते. अस्मच्छब्दस्य यः उच्चारयित तस्मिन्नेव अस्मच्छब्दस्य शक्तिः भवति इति सामान्यतः स्वीकृतः विषयः. परन्तु एवं सति यत्र देवीमाहात्म्य वाक्यं कुत्रचित् श्रूयते, देवी सप्तशतो वा कुत्रचिदस्ति, मया त्वयिहतेऽत्रैव गर्जिष्यन्त्याशु देवताः इति. तत्र सुरथराजर्षिणा पृष्टः मेधामहर्षिः देवीमाहात्म्यं वर्णयितुं. तत्र महर्षिणा एवं वाक्यं प्रयुक्तं, मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः इति उवाच देवी इति. तत्र वस्तुतः देव्या महिषासुरमुद्दिश्य इदं वाक्यं प्रयुक्तम्. एवञ्च वस्तुतः तत्र मया इत्यत्र अस्मत्शब्देन कः विवक्षितः अर्थः इत्युक्ते देवी एव. त्वयि हते इत्यत्र युष्मत्शब्देन च महिषासुरः रूपार्थः एव विवक्षितः. परन्तु स्वसंबोध्यो नाम स्वघटितवाक्यजन्यबोधाश्रयत्वेन वक्त्रभिप्रेतः इत्युक्तम्. एवं सति तत्र अनेनापि महर्षिणा इदं वाक्यं प्रयुक्तं, मया त्वयि हतेऽत्रैव इति अनेनापि वाक्यं प्रयुक्तम् इति कृत्वा एतादृश स्वघटितं यत् वाक्यम् इत्युक्तम् एतादृशमेव वाक्यं स्वीक्रियते. तादृशवाक्यजन्यशाब्दबोधाश्रयः अयं सुरथराजर्षिः भवतु इति अस्यापि इच्छा वर्तते इति कृत्वा एतत् पदस्य सम्बोध्यः तादृशराजर्षिरपि जातः इति कृत्वा एवमेव स्वोच्चारयितरि अस्मत्पदस्य शक्तिः इत्युक्तम्. अत्र तु मया इति शब्दः महर्षिणैव प्रयुक्तः इति कृत्वा मया इत्यनेन अस्मत्शब्देन अयं ऋषिः, त्वयि इति शब्देन च राजर्षिः बुध्येत इति कृत्वा महर्षिणा राजर्षौ हते देवताः आशु गर्जिष्यन्ति इति बोधः स्यात्. एवं देव्याः एवं महिषासुरस्य च बोधो न स्यात्. वस्तुतः तयोः अर्थः बोधनीयः, तौ अर्थौ बोधनीयौ, तयोश्च बोधः न स्यात् इति च. एवं च अनुपपत्तिः आपत्तिश्च अत्र स्यात् इति चेत् सत्यं सामान्यतः स्वोच्चारयितरि इत्येवं क्रमेण उच्यते चेत् अनुपपत्तिः आपत्तिश्च भवेत्. परन्तु इदं स्वोच्चारयितरि इत्युक्ते इदं वाक्यं तेन उच्चरितम् इति निश्चयः अपेक्षितः. अत्र वाक्यगता आनुपूर्वी वर्तते.
मया इत्यादि मत्वादिप्रभृति तावत्पर्यन्तम् आनुपूर्वी वर्तते। इयमेव आनुपूर्वी सामान्यलक्षणा इति स्वीकृत्य तादृशसामान्यलक्षणया निखिलतादृश आनुपूर्वीकं यद्वाक्यं वर्तते, नाम यावन्ति वाक्यानि वर्तन्ते तेषां सर्वेषामपि ज्ञानं प्रत्यक्षं तु भवत्येव सामान्यलक्षणया। एवं सति तादृशनिखिलवाक्यान्तर्गतं देव्युच्चरितमपि वाक्यं भवति इति कृत्वा तादृशवाक्यस्यापि इदानीम् उपस्थितिः जाता इति तादृशवाक्ये देव्युच्चरितत्वस्य ज्ञानं भवति श्रोतुः इति कृत्वा तादृशवाक्यं देव्युच्चरितम् इति ज्ञानं भवति। तथैव एवञ्च तादृश देव्युच्चरितत्वज्ञानम् आयाति चेत् तर्हि तत्र शक्तिः निर्धारिता भवति। एवञ्च मया इति अस्मत् शब्दस्य अर्थः देवी इति अस्य श्रोतुः ज्ञानं भवितुमर्हति इति कृत्वा तादृशज्ञानादेव तत्र शाब्दबोधः निर्वाह्यो भवति। परन्तु इदं सर्वं तत्र भवति यत्र समाना अनुपूर्वी भवति। यदि समाना अनुपूर्वी न भवेत् तत्र का गतिः इत्युक्ते तत्र अन्यादृशी गतिः, तत्र का गतिः इति पश्चात् चिन्तयामः। यदि च इदं वाक्यं देव्युच्चरितं न इति यदा इति कदाचित् तस्य बाधनिष्ठयो भवेत्। कुतः इत्युक्ते तत् अत्र यादृशी आनुपूर्वी वर्तते तद् विभिन्ना आनुपूर्व्यापि कुत्रचित् देवीवाक्यमिति श्रूयते। अतः कदाचित् श्रोतुः सन्देहो वा भवेत् अथवा इदं देव्युच्चरितं वाक्यं न भवति इति निश्चयो वा भवेत् इति कृत्वा तादृशस्थले तथा देव्युच्चरितत्व बाधनिश्चये सत्यपि अगत्य तत्र तद्व्यक्तित्वादिना बाधनिश्चये सत्यपि इदं देव्युच्चरितम् इत्येव भ्रमः स्वीकर्तव्यः इति तत्र देव्युच्चरितत्वभ्रममादाय पश्चाच्च शक्तिं कल्पयित्वा ततश्च तादृशदेव्याः बोधः तद्वाक्यात् निर्वाक्यो भवति। एवञ्च तादृशस्थलेषु भ्रममाश्रित्यैव शाब्दबोधनिर्वाहः कर्तव्यो भवति। यदि च आनुपूर्व्यवच्छेदेनापि देव्युच्चरितत्वाभावनिश्चयः स्यात्, यदि तद्व्यक्तित्वम् इदं वाक्यं देव्युच्चरितं न इति अन्यादृशं, यदि आनुपूर्व्यवच्छेदेनापि नाम मया इत्यारभ्य यावत् त्वया गर्जिष्ठक्लाशदेवताः इत्यन्तं यदुक्तम् इदं सर्वमपि वाक्यं न देव्युच्चरितम् इति विशेषदर्शनं बाधनिश्चयः यदा भवेत् तदा तु तादृशवाक्यात् शाब्दबोधस्तु एष्यते एव। यतः तत्र देव्युच्चरितत्वाभावनिश्चये सति इदं देव्युच्चरितम् इति तु ज्ञानं भवितुं नार्हति। तदभावे च शक्ति आहार्यभ्रमं विना सामान्यतः आहार्यभ्रमे सति भवेत्। आहार्यभ्रमोऽपि वाक्यात् भवति वा? वाक्यात् न, तत्र शक्तिनिर्णायकत्वेन इदं वाक्यं श्रुत्वा इदानीम् इदं वाक्यं देव्युच्चरितं न इति बाधकालिकं यत् ज्ञानं तत्र देवीपरम् इदं देवीपरम् इति ज्ञानं जातं यत्तादृशं ज्ञानं भ्रमात्मकम् इति उपाद्यते। इदं देव्युच्चरितं न इति सत्यपि बाधे पूर्वं देव्युच्चरितत्वाभावनिश्चयः स्यात् तर्हि का गतिः इत्युक्ते तत्र तु तादृशशाब्दबोधो न भवति। कुतः इत्युक्ते आदौ देव्युच्चरितत्वनिश्चये जाते एव अनन्तरं स्वोच्चारयितरि नाम देव्युच्चारयितभावनिश्चयः वक्तुं न शक्यते। देव्युवाच मया तेहते वा इति श्रावणप्रत्यक्षं वर्तते खलु। वाक्यं देव्यो देवी वर्तते, देवी वचनम् इदम् इति वर्तते खलु इति उक्तं। तत् विभिन्नानुपूर्विकं च अन्यत्र वाक्यं दृष्टं स्यात् तर्हि एतादृश आनुपूर्विकानि बहूनि वाक्यानि सन्ति। तत्र समानानुपूर्वं दृश्यते, अन्यत्र तु इतोपि अन्यादृशं वर्तते, परन्तु अर्थस्तु स एव। तथा सति अत्र देव्युच्चरितत्वनिश्चयः एतादृशवाक्ये कथं स्यात् इत्युक्ते यदि न भवेत् तर्हि शाब्दबोधः अपि अस्मात् वाक्यात् न भवेदेव इति तु वक्तव्यम्। एवञ्च एतावता किमायातम् इत्युक्ते एतादृशबोधो न भवति। तर्हि किं तत्र अस्मत्पदस्य कथं शक्तिः, कीदृशी शक्तिः इत्युक्ते स्वतन्त्रोच्चारयतरि अस्मत्पदस्य शक्तिः इति वक्तव्यम्। इदं च स्वतन्त्रोच्चारणं कीदृशम् इत्युक्ते अन्यदीयस्वार्थतात्पर्यकोच्चारण अनधीनमेव उच्चारणम्, अनधीनत्वमेव च स्वातन्त्र्यं भवति। अन्यदीयं यत् स्वार्थतात्पर्यकम् उच्चारणं नाम प्रकृत अस्मत्पदघटितजन्य बोधाश्रयत्वेन या इच्छा तादृश इच्छा प्रयोज्यं यदुच्चारणं तच्च
अन्यदेयं स्वार्थतात्पर्यकम् उच्चारणं भवति। तद् अनधीनं च यद् उच्चारणं तादृश उच्चारणमेव स्वतन्त्रम् उच्चारणम् इति वक्तव्यम्। एवं सति पूर्वोक्तस्थले अत्र महर्षिणा देवी इत्युवाच देवी इत्यन्तं प्रयुक्तमस्ति। तत्र अन्यदेयं यत् स्वार्थतात्पर्यकम् उच्चारणं नाम देव्याः उच्चारणं मया त्वयि हतेत्रैव इत्यत्र देवी उच्चारणं भवति। तादृश स्वार्थतात्पर्यकोच्चारण अधीनमेव च महर्षेः उच्चारणं मया इति शब्दस्य उच्चारणं भवति इति कृत्वा अत्र महर्ष्युच्चारणे स्वातन्त्र्यं नास्ति इति कृत्वा तादृश स्वतन्त्रोच्चारयितरि अस्मत्शब्दस्य शक्तिः भवति न तु एवञ्च तादृशवाक्यात् महर्षेः शाब्दो नाम अस्मत्शब्दात् महर्षेः बोधापत्तिः नास्ति किन्तु देव्याः बोधस्तु जायते। अत्र अन्यदीयं यत् स्वार्थतात्पर्यकम् उच्चारणम् इति क्रमशः विशेषणानि दत्तानि। अन्यदीयत्वं नाम प्रकृत उच्चारणकर्तृभिन्नं यत्किञ्चित् कर्तृकम् इति वक्तव्यम्। अन्यदीयत्व अनिवेशे स्वार्थतात्पर्यकोच्चारण अनधीनमेव उच्चारणं स्वतन्त्रोच्चारणम् इति स्यात्। एवं सति यत्र केनचित् मैत्रेण अहं गच्छामि इति प्रयुक्तम् पार्श्वस्थं प्रति स च एतत् वाक्यं सम्यक् न श्रुतवान् अतः पुनः तं प्रति बोधयितुं पुनः अहं गच्छामि इति प्रयुक्तवान्। तत्र तु पूर्वम् एकम् उच्चारणं वर्तते स्वार्थतात्पर्यकम् उच्चारणं वर्तते तदधीनमेव च पुनः इदम् उच्चारणं वर्तते इति कृत्वा अधीनम् इति प्रयोज्यत्वरूपेण कार्यकारणभावः इति नास्ति। पूर्वं तु तेन इदं प्रयुक्तमेव परन्तु सर्वत्रापि तादृशपूर्वप्रयोगः अपेक्षितः इति तु नास्ति एव। तेन सम्यक् न श्रुतं किमिति पृष्टम् अतः पुनः अनेन वाक्यं प्रयुक्तम् अथवा पूर्वं सविस्तृतं प्रयुक्तम् इदानीं तु संक्षेपतः यावदपेक्षितं तावत् च उक्तम् इदानीम्। एवञ्च तत्र सन्देहनिवृत्त्यंशः यः वर्तते तावन्मात्रमेव तन्निवारकतया एव यत्किञ्चित् प्रयुक्तं स्यात्। तर्हि तादृशवाक्यसन्दर्भे तु पूर्ववाक्याचारण अधीनत्वं तु वर्तते एव इति कृत्वा अवशिष्टभागे ज्ञापनार्थं पुनश्च अस्मदस्य उच्चारणम् इदानीं कृतं सम्पूर्णस्य वाक्यार्थस्य अवगमनाय पूर्वं वाक्यम् अपेक्ष्यते। एवञ्च पुनः अस्मत्पदघटितमेव वाक्यम् अहं गच्छामि इति प्रयुक्तं तत्र स्वार्थतात्पर्यकोच्चारण अधीनमेव अत्र इदम् उच्चारणं भवति इति कृत्वा अनधीनोच्चारणं न भवति इति कृत्वा कदाचित् अहं गच्छामि इति यत्र मैत्रेण प्रयुक्तं तत्र अस्मत्शब्दस्य मैत्ररूपार्थस्य द्वितीयोच्चारणे स्वातन्त्र्यं न बुध्येत अतः अन्यदेयत्वम् उक्तम्। अत्र तु स्वीयत्वमेव तादृश उच्चारणे वर्तते इति कृत्वा ततः मैत्रबोधः उत्पादयितुं शक्यते नाम विशिष्टाभावः सम्पन्नो भवति। एवं स्वार्थतात्पर्यकम् उच्चारणम् इति वर्तते। तत्र स्वार्थतात्पर्यकत्व अनिवेशे स्वार्थतात्पर्यकत्वं नाम प्रकृत अस्मत्पदघटित वाक्यजन्यबोधाश्रयत्वेन या इच्छा तादृश इच्छया प्रयोज्यत्वम् इति वक्तव्यम् अप्रयोज्यत्वं च अनधीनत्वम् इति वक्तव्यम्। तात्पर्यकत्वं नाम इच्छाधीनत्वमेव अन्यदीय प्रकृत अस्मत्पदघटित वाक्यजन्यबोधाश्रयत्वेन या इच्छा तादृश इच्छा प्रयोज्यत्वम् उच्चारणे एवं तादृश उच्चारण अनधीनत्वम्। एवञ्च तात्पर्यकत्व अनिवेशे यत्र कश्चित् अस्मत्पदस्य शक्तिं व्युत्पादयितुम् इच्छति आदौ मया गन्तव्यं पश्चात् त्वया इत्युक्तं तत्र पार्श्वस्थः अस्मत्पदस्य शक्तिम् एतावत् पूर्वं तु न गृहीतवान् पश्चात् च एतद्वाक्यश्रवणसमनन्तरम् अयं निर्गतः यः पूर्वं वाक्यप्रयोक्ता स च निर्गतः तादृशनिर्गमनोत्तरं मया गन्तव्यम् इति अनेन प्रयुक्तम्। एवञ्च तादृशगमनरूपक्रियया अनेन शक्तिः निर्धारिता अस्मत् शब्दस्य उच्चारयितुं शक्तिः इति अनेन निर्धारिता। पश्चात् अनेनापि मया गन्तव्यम् इत्युक्त्वा च निर्गतं श्रोत्रा च नास्ति मया गन्तव्यम् इति प्रयोजकेन प्रयुक्तं। तदनन्तरं श्रोता मया गन्तव्यम् इति आदौ मया गन्तव्यं पश्चात् त्वया इति तेन उक्तम्। इदानीम् अस्मत् शब्दस्य शक्तिः तेन न गृहीता
श्रोत्र पूर्वं तादृशगमनरूपक्रियया तेन शक्तिः निर्धारिता अस्मत्पदस्य उच्चारयतरि शक्तिः इति निर्धारिता जानाति अस्मच्छब्दस्य अर्थं न जानाति अत एव गमनरूपक्रियया इत्युक्तं खलु एवञ्च तदनन्तरम् अनेनापि मया गम्यते इति वा मया गन्तव्यम् इति वा प्रयुक्तम् एवञ्च अनेनापि अस्मच्छब्दः प्रयुक्तः सः उच्चारयितरि शक्तिः इति जानाति सः उच्चारयिता भवति श्रोता इदानीम् एवञ्च पश्चात् मया गन्तव्यमिति तेन उक्तमेव इति अनेनापि निर्गमनं कृतमस्ति तत्र मया इति प्रयुक्तं च आपत्तिः इदानीं तत्र तस्य बोधः स्यादित्येव खलु न स्वातन्त्र्यं तत्रापि वर्तते मया गन्तव्यमिति यः द्वितीयप्रयोगः वर्तते तादृशवाक्यघटक अस्मत्पदस्यापि स्वतन्त्रोच्चारणकर्तृत्वं तु वर्तते एव तन्नस्य स्वार्थतात्पर्यकत्वम् इत्यस्य विचारार्थं खलु प्रवर्तते एवम् इदानीं स्वार्थतात्पर्यकत्वं तस्यापि अस्ति खलु प्रकृतवाक्यजन्यबोधाश्रयत्वेन इच्छा प्रयोज्यं यदुच्चारणं तादृश उच्चारण अनधीनत्वम् इत्येव खलु उक्तं तदनिवेशे अन्यदेयस्वार्थतात्पर्यकोच्चारणमेव वर्तते स्वम् इत्युक्ते अस्मत्पदस्य अर्थः अतः अन्यदेयस्वार्थतात्पर्यकोच्चारण अधीनमेव वर्तते स्वार्थतात्पर्यकत्व अनिवेशे अन्यदेयोच्चारण अधीनमेव इदमुच्चारणं जातं तावदेव भवतु इदानीं द्वितीयवाक्यस्य उच्चारणं प्रवृत्तस्तु साधतात्पर्यकत्वम् इत्यस्य परन्तु इदानीं तदनिवेशे न अधीन उच्चारण पूर्वं मया गन्तव्यं पश्चात् त्वया इति तेन प्रयुक्तं खलु तदनन्तरमेव खलु अनेन प्रयुक्तं श्रोत्रप्रयुक्तम् एवं द्वितीयं तर्हि अन्यदेयोच्चारण इत्यस्यैव अत्रापि सार्थक्यं लभ्यते स्वार्थतात्पर्यकत्वं वर्तते वा न वा इति विचारः खलु कर्तव्यः एवं तत्रापि शक्तिग्राहकतया उक्तं न तु वस्तुतः शक्तिग्राहकत्वेनैव तेन पूर्वं प्रयुक्तं न तु वस्तुतः तादृश अस्मत्पदघटितवाक्यजन्यबोधाश्रयत्वेन इच्छा तु तत्र नास्ति अस्तु बोधयितुमेव तावन्मात्रमेव तद् घटितसमग्रवाक्यार्थस्य बोधः भवतु इति इच्छा तु नास्ति इच्छा विषय तावन्मात्रं तु स्वीकर्तव्यमेव वाक्यजन्यबोधाश्रयत्वेन इच्छाविषये प्रयोज्यत्वं तत्र इदानीं कथं वक्तव्यम् अनधीनं यदुच्चारणम् जिज्ञासा कुत्र वर्तते वक्त्रा मया गन्तव्यमिति प्रयुक्तं तदनन्तरं श्रोत्रापि तयैव अनुकूल्या मया गन्तव्यमिति प्रयुक्तम् इदा श्रोतृप्रयुक्तवाक्ये अस्मच्छब्दस्य को वा अर्थः इति निर्णयः तत्र स्वार्थतात्पर्यकः कथं वा कर्तव्यमिति विचारः तदुच्चारणस्यापि स्वातन्त्र्यं वर्तते तदुच्चारणस्यापि वस्तुतः स्वातन्त्र्यं वर्तते एव परन्तु किं वक्तृवाक्यस्थ अस्मच्छब्देन तथा न भवति खलु श्रोतु द्वितीयवक्तुः इदानीं भवद्भिः विवक्षितः अर्थः अयं भाति यदा वक्त्रा मया गन्तव्यमिति प्रयुक्तं तत्र अस्मच्छब्दविचारः इदानीं क्रियते तदनन्तरं श्रोत्रापि मया गन्तव्यमिति वाक्यं प्रयुक्तं तत्रापि स्वतन्त्रोच्चारणं वर्तते एवञ्च तस्य मैत्रस्यापि प्रथमवक्तृच्चारित अस्मच्छब्दस्य अर्थः सः मैत्रः अपि भवेदिति विचार्यते वा विचारणा श्रोतृवाक्ये श्रोतृ नाम श्रोतुः यद् उच्चारणं वर्तते नाम तत्र शक्तिः न स्यादित्येव आपत्तिः उच्यते सामान्यतः अन्यदेय उच्चारण अधीनं यदुच्चारणम् इत्युक्ते श्रोतृवाक्योच्चारणं भवति वस्तुतः अनधीनम् एव उच्चारणम् अपेक्षितम् अत्र तु अधीनम् उच्चारणं वर्तते इति कृत्वा शरीरे
शरीरे अनिदीय उच्चारण अनधीनत्वं प्रविष्टमिति कृत्वा तत्र वक्त्रा उच्चारितं यद्वाक्यं तद् अधीनमेव श्रोतुः मैत्रस्य अस्मच्छब्दार्थता न स्यात् इत्यावश्यकं न स्यात् इत्यापत्तिः अतः स्वार्थपरत्वम् इति वक्तव्यं तत्र तु शक्तिग्राहकत्वमेव शक्तिग्रहो भवतु इति तात्पर्यमेव वर्तते न तु प्रकृत अस्मत्पदघटितवाक्यजन्यबोधाश्रयत्वेन या इच्छा इत्युक्तौ तस्य समग्रवाक्यार्थबोधो भवतु इच्छा नास्ति किन्तु शक्तिग्रहो भवतु इत्येव न भवेत् यत्र भवति तत्र स्वीकर्तव्यं तात्पर्यमित्युक्तं खलु न वस्तुतः वाक्यं प्रयुज्य न यङ्कमपि उद्दिश्य वाक्यं प्रयुज्यते चेत् तस्य बोधो भवतु इत्येव इच्छा भवति विवक्षां विना न भवति तत् सत्यं बुभुक्षा तु भवति बुभुक्षा बुबोधेशा तु भवत्येव परन्तु अत्र तु इच्छा या वर्तते सापि भवेत् उज्यं यदुच्चारणं वस्तुतः तेन प्रयुक्तं तु एतादृशतात्पर्येण न तत्र अनिवार्यतया सोऽपि तादृश इच्छापि भवतु नाम न तत्र अर्थबाधः एतादृश इच्छा श्रोतवाक्ये किम् अस्ति श्रोतवाक्यस्य अस्मच्छब्दस्य इदानीं श्रोता अर्थो न स्वीक्रियते खलु इत्येव इदानीं श्रोतृवाक्येन पुनः अन्यः खलु बोद्धव्यः श्रोतवाक्यस्य श्रोतवाक्यजन्यबोधाश्रयत्वेन इच्छाश्रयः अन्यः इच्छाश्रयः अन्यः एवञ्च तादृश स्वघटितवाक्यजन्यबोधाश्रयत्वेन या इच्छा वस्तुतः श्रोतृवाक्यस्य किं वा तात्पर्यं भवतु इदानीं तत्र तदुच्चारणकर्तरि शक्तिः वक्तव्या भवति नाम तदर्थत्वम् उपपादनीयं भवति अतः श्रोतृवाक्यं यद्वर्तते पुनः श्रोता एतादृशवाक्यजन्यबोधाश्रयः अन्यः भवतु इति विवक्षति वा न वा इति सः अन्यो विषयः पूर्वतन वक्तृवाक्यमेव स्वीक्रियते तत्र तादृशी इच्छा नास्ति इति नार्थः किन्तु अस्य एतादृश उच्चारणे प्रयोजिता इच्छा परम् अस्य शक्तिग्रहो भवतु इत्येव नाम गमनादिरूपक्रियया एतादृश शब्दे शक्तिग्रहो भवतु इति इच्छा वर्तते तादृश इच्छयैव अनेन प्रयुक्तम् अतः इच्छा भवतु इति वर्तते इति अतः तत्रापि स्वातन्त्र्यं न स्यात् अतः स्वार्थतात्पर्यकम् उच्चारणम् इति वक्तव्यम् इदं च स्वार्थतात्पर्यकत्वं पूर्वोक्तमेव स्वार्थतात्पर्यकत्वं न उच्चारणे विशेषणं दत्वा तद् अनधीनत्वम् अत्र विशिष्टाभावः सम्पादनीयः वस्तुतः अन्यदीय उच्चारण अधीनमेव उच्चारणम् अस्य वर्तते अतः द्वितीय उच्चारणे अनधीनत्व प्रतियोगी उच्चारणे इदं स्वार्थतात्पर्यकत्वम् इति विशेषणं दत्वा तथा विशिष्टाभावः सम्पाद्यते अतः अन्यदीयं नाम प्रकृत अस्मत्पदकर्तृ इदानीं श्रोतृवाक्यं यद् वर्तते तद् अन्यदीय उच्चारणाधीनं यद्यपि भवति परन्तु साधतात्पर्यको न भवति तत्प्रयुक्ताभावः एवञ्च अनधीनत्वम् उच्चारणे सम्पाद्यते स्वार्थतात्पर्यकत्वाभावः प्रयुक्तः तदेव अन्यदीय उच्चारण अधीनं भवति यद्यपि तथापि स्वार्थतात्पर्यकत्वाभावः प्रयुक्तः विशिष्टाभावः सम्पाद्यते एवञ्च अन्यदीय उच्चारणाधीन अन्यदीय स्वार्थतात्पर्यक उच्चारणम् आगतम् अतः अस्मच्छब्दार्थः श्रोतापि भवति यद्यपि अन्यदीयोच्चारणाधीनत्वम् अस्ति परन्तु स्वार्थतात्पर्यकत्वं तत्र नास्ति इति कृत्वा अन्यदीय स्वार्थतात्पर्यकोच्चारण अधीनत्वं नास्ति अनधीनत्वं सम्पाद्यते
बोधो भवतु इति इच्छा वस्तुतः नास्ति, तस्य शक्तिग्रहो शक्तिनिष्ठः भवतु इति इच्छा। श्रोतुः शक्तिग्रहो अस्ति इति निश्चये अत्र सत्येव इच्छायां भेदः कल्पितः। हा। इच्छायां भेदः कल्पितः। वाक्यार्थज्ञानाश्रयः सः भवतु इति इच्छा नास्ति, इच्छा नास्ति। परन्तु एतद् अक्षपदस्य शक्तिग्रहो भवतु इत्येव इच्छा भवति। तादृश इच्छाधीनः अयं प्रयोगः इति वस्तुतः तेन इदं सर्वमपि तस्य शक्तिं व्युत्पादयितुमेव प्रयुक्तमस्ति। अतः वाक्यार्थबोधः तस्य भवतु इति इच्छा आवश्यकी चेत् तस्य शक्तिग्रहः अस्ति इति निर्णयोऽपि अपेक्षितः, अथवा शक्तिग्रहभावनिश्चयाभावोऽपि वा अपेक्षितः। अस्य शक्तिग्रहो नास्ति इति निश्चयाभावोऽपि वा वक्तुः अपेक्षितः। इदानीं शक्तिं व्युत्पादयितुमेव इदं प्रयुक्तम् इति कृत्वा तत्र एतादृश इच्छा तु बोधाश्रयः सः भवतु इति इच्छा न भवति, किन्तु अस्य शक्तिग्रहो भवतु इति इच्छा। तादृशी इच्छा न भवत्येव इति सर्वत्र किं निषेधः न क्रियते। वाक्यं तत्र अस्मच्छब्दार्थविचारः इदानीं क्रियते, तर्हि पदार्थज्ञानपूर्वकं खलु वाक्यार्थः सम्पादनीयः। तस्य तावत् अस्मच्छब्दार्थ एव इदानीं विचार्यते विषयः। तस्यावस्थायाम् इदानीं पदस्य शक्तिविचारः क्रियते। अस्मच्छब्दस्य अर्थः कः तत् निर्णयानन्तरं पदार्थज्ञाने जाते, तदनन्तरं वाक्यार्थबोधः। इदानीं तावत् वाक्यार्थबोधो नास्ति, अस्मच्छब्दस्य शक्तिग्रहः तावत् इदानीम् इच्छया जायते इत्येवं विचारणीयम्। एवञ्च वाक्यार्थः इदानीं न जातः, अस्मच्छब्दार्थः एव विचिकित्सितः। अस्मच्छब्दार्थः कः इति ज्ञानानन्तरं खलु वाक्यार्थः। एवञ्च अतः स्वार्थतात्पर्यकत्वम् उच्चारणविशेषणं दातव्यम्। एवञ्च पूर्वोक्तस्थले देव्युवाच इत्यादिस्थले विवक्षितः अंशः बहु वर्तते शक्तिविचारे वाक्यार्थः। अस्ति। एवं वस्तुतः इति अयं कल्पः न समीचीनः, किन्तु वस्तुतस्तु इत्यनेन पुनः परिष्कृतः। वाक्यान्तरस्थक्रिया नाम कथनरूपा क्रिया, तादृशक्रिया कर्मत्वेन स्वघटितं यद् वाक्यं नाम अस्मत्पदघटितं मया त्वयहते इत्यादि वाक्यं भवति। तादृशवाक्यार्थबोधेच्छया उच्चारणं नाम देव्या महिषासुरं प्रति मया त्वयहते इति वाक्यार्थबोधाश्रयः महिषासुरो भवतु इच्छया उच्यते। अतः तादृश इच्छाधीनं यद् उच्चारणं नाम उच्चारणकर्तृत्वं देव्याः वर्तते। अत्र तु महर्षिस्थले तु तथा आपत्तिर्नास्ति। कुतः इत्युक्ते वाक्यान्तरस्थक्रिया इत्युक्ते उक्तिरूपा क्रिया क्रियते, तादृशक्रिया कर्मतापन्नः यः वाक्यार्थः इत्युक्ते नाम स्वघटितवाक्यार्थो नाम तादृश गर्जनपर्यन्तरूपः अर्थः, तादृशबोधाश्रयः अयं भवतु नाम तन्मात्रबोधाश्रयः राजा भवतु इति तु अस्य इच्छा नास्ति इति कृत्वा, किन्तु इति उवाच देवी इत्यन्तमेव वाक्यार्थबोधः महर्षे राजर्षेः भवतु इति अस्य इच्छा वर्तते इति भेदः वर्तते इति एवं वाक्यान्तरस्थक्रियाकर्मतापन्ना इति वर्तते। तत्र वाक्यान्तरस्थत्वम् इति किमर्थं विशेषणं दातव्यम्?